ॐ गणानां त्वा गणपतिं हवामहे गङ्गवीणां तदङ्गकलसाराधनं करिष्ये। आदौ गणपतिपूजा च कलशाराधनं करिष्ये। कलशस्य मुखे ॐ गणानां त्वा गणपतिं हवामहे गङ्गवीणां सर्वस्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजिभिर्वाजिनीवती नामयत्रैवतो सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवों। श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओं। देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति स्थानो मन्द्रे जिनो सिञ्जुवानादेनुर्वा कस्मानुपसुश्रदयतु अयं मुहूर्तः सुमुहूर्तोऽस्तु। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलान्तया संस्मरणात्पुंसां सर्वतो देवमङ्गलं लाभस्तेषां जयस्तेषां कृतस्तेषां पराभः येषामिन्देवरस्यां हृदयस्थो जनार्दनः आपदां वर्धानं दातारं सर्वसंदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। शुक्लां भरदं विष्णुं शशवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रिं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयैर्भूतिर्ध्रुवा निधिर्मतिर्मः मतिर्मम स्मृते सकलकल्याण भाजनां यत्र जायते पुरुषस्तमदा नित्यं प्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं यतनं हरिः ॐ। लाभस्तेषां जयस्तेषां कृतस्तेषां पराभः येषामिन्देवरस्यां हृदयस्थो जनार्दनः आपदां भर्तारं दातारं सर्वसंदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तु ते। श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शशिपुरन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमः। ॐ आचम्या केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा ऋषिकेशपद्मनाभपदवृद्धिं पुरुषोत्तमदर्शनासुमा अच्युत उपेन्द्र धुरन्धर हरये श्रीकृष्ण श्रीकृष्णमूर्ति परब्रह्मणे नमो नमः। मेरोः प्रश्नश्रीकुर्मदेवता सुतलं छन्दः स्नेहविनियोगः आनन्दासनमानुपरमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः महः जनः तपः सत्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। शुभे सपनिमत्ते ब्रह्मणः द्वितीये परार्धे श्वेतवराह कल्पे वैश्वतुन्दरे कलियुगे प्रथमपदे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे संस्थदेवता ब्राह्मण गुरुहरिसनतोस्मनोत्तमानव्यवहारिकचान्द्रमानेन श्री पराभवनाम संवत्सरे उत्तरायणे आषाढमासे पाड्यम्यां शुभवासरे शुभनक्षत्रे शुभयोग शुभनयं सुपतितो श्रीमान् हरदसगोत्रः वेङ्कटनागेश्वरशङ्करशास्त्री श्रीमतः हरदसगोत्रस्य वेङ्कटनागेश्वरशङ्करशास्त्री श्रमनामधेयस्य धर्मपत्नी वाणीनामधेयस्य सकुटुम्बस्य सपुत्रस्य सपुत्रिकस्य क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं मम धर्मातगां मोक्षचतुर्स्थित्यर्थम् आचन्द्रार्कं वंशाभिवृद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं वाराही नवरात्रिसमये प्रथमदिवसे कलशाराधनं कृत्वा तदनन्तरं षोडशनामपूजां करिष्ये। आदौ निर्विघ्नेन परिसमाप्त्यर्थं गणपतिपूजां करिष्ये। तदङ्गकलशाराधनं करिष्ये। कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः मूले ततस्तस्थितो ब्रह्मा मध्ये मातृगणाश्रिताः कक्षोदसागरः सर्वे सप्तद्वीपा वसुन्धरः ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अङ्गे च सर्वे कलशां समाश्रिताः। आ कलशे गन्धं पुष्पम् अक्षतं निक्षिप्त हस्ते। हस्तेन साहाय्य आकलसे सुधावती पवित्रे परिषत् वर्तते। आपो वा इदं सर्वं स्वभूतान्यापप्राणावापो स्वापो नमापमृतमाप सम्राडापो विराडाप स्वराडाप चन्द्रगुष्याप जयजुगुष्याप यजुगुष्याप सत्यमाप सर्वदेवतापो भूर्भुवस्सुरापं गङ्गे जयमुने जैव गोदावरी सरस्वती नर्मदा गारे कावेरी जलस्मिन् सन्दं गुरु आयान्तु। श्रीमहागणपूजार्थं दुर्दशेकारकः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष देवम् आत्मानं च सम्प्रोक्ष। ओम श्रीदेव क्षिप्रं प्राणमहनो देहि भोगं यत्पुष्य मधुरमुच्चरं मणपते प्रणयान स्वस्ते मे प्राणाहं नतमाप प्राणानैव धर्मभूयते। ओम श्रीदेव चक्षुप्रं प्राणमहनो देहि भोगं यत्पुष्य मधुरमुच्चरं मणपते प्रणयान स्वस्ते मे प्राणाहं नतमाप प्राणानैव धर्मभूयते। ओम श्रीदेव क्षिप्रं प्राणमहनो देहि भोगं यत्पुष्य मधुरमुच्चरं मन्मते मृडयान स्वस्त्यं तमे प्राणाहं प्रथमाप प्राणानैव सर्वभवति। ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजन्मय समानाय स्वाहा। ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजन्मय समानाय स्वाहा। ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजन्मय समानाय स्वाहा। श्रीमहागणाधिपतये नमः। आवाहयामि आसनं समर्पयामि पादयो पाद्यं समर्पयामि पादयो पाद्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्थापयामि। आपो इष्टामय अभुवसान उद्यतदातनामहरणाय चक्षुषे वसुधैरव मातरः स्मारङ्गमापवो न्यस्यश्रेयाय जन्मता भोजनाय जनः शुद्धोदकस्थानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। सुदगा पूज्यमानाः अभिचन्द्रापत्वेन हिरण्याभ्यस्यनो रत्नो देव सोम। श्रीमहागणाधिपतये नमः। वस्त्राब्दम् अक्षतां समर्पयामि। यज्ञोपवेदं परमं पवित्रं प्रजापतिर्यः सहजं पुरस्तात्तु आयुष्यमग्रिं प्रतिमुञ्च सुब्रह्मयज्ञोपवेदं बलमस्तु तेजः। श्रीमहागणाधिपतये नमः। यज्ञोपवेदार्थम् अक्षतां समर्पयामि। गन्धद्वारान्तरा दशानित्यपुष्टं प्रेषणीं श्रीं श्रीमहागणाधिपतये नमः। दिव्यश्रीचन्दनं समर्पयामि। दिव्यश्रीचन्दनं समर्पयामि। आयनलेपरारेण दुर्वारोन्तु पुष्पिणीः अर्धस्य पण्ड्रेकानि समुद्रस्य गुहाय मे। श्रीमहागणाधिपतये नमः। ओम सुमुखाय पुष्पे पूजयामि। ओम सुमुखाय नमः एकदन्ताय नमः गणाय नमः गजगणकाय नमः लम्बोदराय नमः गणाय नमः गणराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः सर्पगणाय नमः हेरम्बाय नमः स्कन्दपूर्वजाय नमः सरस्वतीप्रदायकाय नमः श्रीमहागणाधिपतये नमः। षोडशनाम पूजां समर्पयामि। वनस्पतिर्भवेदिवे नानागन्धैर्सुसुन्मितः आद्येय सर्वदेवानां मुहुवयं मृदुगुयतां। श्रीमहागणाधिपतये नमः। धूपमाग्रापयामि। साध्यं मन्यायजं गृहाणमङ्गलं दीपं त्रैलोक्यसिंहापः भक्त्यादीपं प्रवच्यामि। देवाय परमात्मने त्राहि मां नरकाद्घोर दिव्यज्योतिर्नमोस्तुते। श्रीमहागणाधिपतये नमः। दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। अवसरार्थं निवेदनं समर्पयामि। निवेदनं ओं भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात्। सत्यमुद्यमं तमसोमं सन्मसि अङ्गदेवते। श्री महागणाधिपतये नमः। फलान् निवेदयामि। ओं प्राणाय स्वाहा, ओं ज्ञानाय स्वाहा, ओं उदानाय स्वाहा, ओं समानाय स्वाहा। ओं मध्ये मध्ये उदकपानीयं समर्पयामि। हस्तप्रक्षालयामि, पादप्रक्षालयामि, दुधाचमनीयं समर्पयामि। भोगे वलयस्य कर्पूरैनागवलयधरितं मुक्ताजूर्णेन संयुक्तं ताम्बूलं प्रतिगृहीतां ताम्बूलजल्पनार्थम् अक्षतां समर्पयामि। अक्षतां समर्पयामि। आनन्दकर्पूरनीराजनम् आनन्दकर्पूरनीराजनं सम्राजं च विराजं च अभिश्रीर्याजनगृहे लक्ष्मीनाश्चयामकेतयाम सुगुंजामसि सन्ततश्रीरस्तु। समस्तमङ्गलानि भवन्तु। नित्यश्रीरस्तु। नित्यमङ्गलानि भवन्तु। नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। श्रीमहागणाधिपतये नमः। आनन्दकर्पूर नीराजनं दर्शयामि। आनन्दकर्पूर नीराजनं दर्शयामि। ॐ आनन्दः आनन्दकर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। नमः पार्वतीपतये। शृङ्गचेदन्धच कपिलो गजनगाः लम्बोदरस्य विघ्नो विघ्नराज गणाधिपः धूमकीर्तः गणाध्यक्षः बालचन्द्रो गजानन वक्रतुण्डः हेरम्बस्कन्दपुरुषः षोडशनामानि पठे शृणुयादपे विद्यारम्भे विवाहे प्रवेशे निगमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्य न जायते। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीमहागणाधिपतये नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। अन्यानि पापानि जन्मान्तरभूतानि च तानि तानि प्रसन्ते प्रदर्श्य पदे पदे पापोऽहं वा हनुमानं वा पापात्मा पापसम्भव त्राहिमान् कृपया देवी शरणगतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष परमेश्वर। यदक्षपदभृशमात्रा हीनं यद्भवेत् क्षन्तु महार्य देवेतं स्कलनायक मन्त्रहीनं क्रियाहीनं भक्तिहीनं परात्परे यत्पूजं मया देव परिपूर्णं दशसति। ॐ यज्ञेन यज्ञमयिनं देवाः तानि धर्माणि प्रथमान्यासं ते हनागं महिमानस्य यत्र पूर्वे साध्या सन्ति देवाः। श्रीमहागणाधिपति यदास्थानं प्रवेशयामि सोमनार्थे पुनरागमनाय च पूर्वं सोमनार्थे पुनरागमनाय च वाराही नवरात्रि समये नवग्रहाराधनमहं करिष्ये। ॐ ॐ आकृष्णेन रजता वर्तमानो निवेशयन् अमृतं मज्जं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन्नो अग्निदोतं मृडीमहे होतारं विश्वं असेद्यस्य सुकृतं कर्तृत्वाय प्रचेतसे मे दृष्टमाय तविषे वोचेन सन्दमोगं मृदे दे कलशेन देवता पृच्छति देवता सहित सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। आप्यायस्व समेतदेवस्य भवावाजस्य सङ्गते अस्मे सोमो प्रवेदन्तर्विश्वानि भेषज अग्निं च स्वशम्भुमापस्य विश्वभेषजीः गौरीमिमाय सलनन्दक्षते एकपति द्विपति चतुष्पति अष्टापति नवपति बभूषि सहस्राक्षरा परमेव्यमन् परमेव्यमन् अधिदेवता प्रत्यधिदेवता सहित कलशेन चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि। अग्निर्मूर्धादिव गगुत्पतिः पृथिव्यायम् अभागं रेतागुंसि जन्मति श्रवणा पृथिवी भवानुष्टरा निवेशिनी यच्चान सम्पदाः क्षेत्रस्य पतिना वैगुम्यतेनैव जयमसि गामसमं पोषयित्वा स नो मृणात् ईदृशी कलशेन अधिदेवता प्रच्युतिदेवता सहित अङ्गारग्रहमावाहयामि स्थापयामि पूजयामि। उद्बुद्ध्य स्वाग्ने प्रतिजा गृहेणामिष्टापूर्ते सकुं सुचेतामयं च पुनर्स्व पितरं युवानं मन्वाताकुं सिद्वैतं इदं विष्णुर्विचक्रमे त्रेधा निदते पदं समूढमस्य पादुत्सुरे सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपाद सभूमि सुत उत्पाददशाङ्गुलं कलशेन अधिदेवता प्रत्यधिदेवता सहित बुधग्रहमावाहयामि स्थापयामि पूजयामि। बृहस्पते अधिहधर्योराः द्युमद्युविभातिगतुमज्जनेषु यद्येते च सप्तप्रजा तदस्मात् द्रविणं क्षेत्रं ब्रह्मज्ञानं प्रथमं पुरस्ताद्विषयमतः वेनावः स बुद्ध्या उपमास्य विवः इन्द्रं वो सुतस्पर्यवामहे जनेभ्यः अस्माकमस्तु केवलः। कलशेन अधिदेवता प्रत्यधिदेवता सहित बृहस्पतिमावाहयामि स्थापयामि पूजयामि। शुक्रन्ते अन्यत् यजन्ते अन्यत् विश्वरूपे हनिद्योरवासि विश्वाहि माया अवशिष्पदावो भद्राते भूषणनिहरातिरस्तु इन्द्राणी मोसनारिषु सुपत्नीमहमस्रवं न ह्यस्यापरञ्जनजनसामरदेवतिः यन्त्रमरुत्व यवायु सोमं यदा साध्याते अभिवस्यतस्य तव प्रणीति तव सुरसर्वन्ना विवासन् कवै स्वेज्ञाम्। कलशेन अधिदेवता प्रत्यधिदेवता शुक्रग्रहमावाहयामि स्थापयामि पूजयामि। समग्निरग्निभिस्करत्यमस्तपतु सूर्यः संवातवात् वरपापसृतः यमाय सोमगुं सुनुत यमाय जुहुताभिः यमगुं यज्ञो गच्छत् यज्ञदूतो अलङ्कृतः प्रजापतेन त्वदेतान्यो विश्वा जातानि परितः बभूव यत्कामसे जुहुमस्तन्नोऽस्तु वैगुस्यामपतयोरिणां कलशेन अधिदेवता प्रत्यधिदेवता सहित शनिग्रहमावाहयामि स्थापयामि पूजयामि। कयानचित्रा भूतोदा सदा सखाः कयाशिष्यया वृता आयङ्गपुरुषक्रमे दशमं मातरः पुनः पितरं च प्रयं शुभः। नमोऽस्तु सर्पेभ्यो ये केच पृथिवीमनोयन्तरिक्षे देवेभ्यः सर्पेभ्यो नमः। कलशेन राहुग्रह अधिदेवता प्रत्यधिदेवता सहित राहुग्रहमावाहयामि स्थापयामि पूजयामि। केतुं कुरुन्वन्नकेतवेऽपि सौमव्यापेषसि संसद्भिरजायताः सचित्रचित्रं चितयन्तमस्मे चित्रसबन्धं चन्द्रान्वयं पुरवीरं चन्द्रचन्द्राभिर्गृहते युवस्व। कलशेन अधिदेवता प्रत्यधिदेवता सहित केतुग्रहमावाहयामि स्थापयामि पूजयामि। इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः। अस्माकं कलशेन प्राग्भागे इन्द्रदिक्पालकमावाहयामि स्थापयामि पूजयामि। अग्निं वृणीमहे अवतारं विश्वम् अस्य यज्ञस्य कृतम् अस्य यज्ञ आग्नेयदिग्भागे अग्निमावाहयामि स्थापयामि पूजयामि। यमाय सोमुखं सुहृदा यमाय जुहुदाभिः यमगुं यज्ञो गच्छति यज्ञदूतो अलङ्कृतः यज्ञदूतो अलङ्कृतः। दक्षिणभागे यमदिक्पालकमावाहयामि स्थापयामि पूजयामि। मोषणपरा निरुहति ध्रुवणावधीत् पदे सुदुश्रया सह। नैऋत्यदिग्भागे नैऋत्यमावाहयामि स्थापयामि पूजयामि। इमं मे वर्णश्रुतियः मज्जाजमोडय श्यामसुराजिगे। पश्चिमदिग्भागे वर्णमावाहयामि स्थापयामि पूजयामि। तव वायौ तस्परि त्वसृजा मातरद्भुतः अमांस्यो वृणीमहे। वायुदिग्भागे वायुदिक्पालकमावाहयामि स्थापयामि पूजयामि। सोमो देवानागं सोमो अर्वन्तमागं सोमो वीरं कर्मण्यं ददातु तासादन्यं न विदध्यगुं सखेयं पितुः श्रवणं यो ददातस्मै। उत्तरदिग्भागे कुबेरमावाहयामि स्थापयामि पूजयामि। तमीशानं जगदसस्पतिं जन्मसे वयं पोषाणायता वेदसाम सत्कृते रक्षापादस्वस्तये। ऐशान्यदिग्भागे ईशानमावाहयामि स्थापयामि पूजयामि। ऊर्ध्वं भूषणावोत ये तिष्ठा देवो नः सविते ऊर्ध्वो वाजसन्ताय धञ्जिभिर्वागद्भिर्विवयामहे। ऊर्ध्वदिग्भागे ऊर्ध्वपुरुषमावाहयामि स्थापयामि पूजयामि। ऊर्ध्वपुरुषमावाहयामि स्थापयामि पूजयामि। स्योना पृथिवी भवनशरा निवेशिनी यच्चानन्दपदः। अधो दिग्भागे पृथिवीमावाहयामि स्थापयामि पूजयामि। दुर्गामावाहयामि स्थापयामि पूजयामि। गणानां त्वा गणपतिं हवामहे गङ्गवीणामुपस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः दसादनम्। ओम गणपतिमावाहयामि स्थापयामि पूजयामि। ओम क्षेत्रस्य पत्नाविहितेन विजयमहि गामस्मं पोषयित्वा सर्वं क्षेत्रपालकमावाहयामि स्थापयामि पूजयामि। वास्तोस्पते प्रतिजानाहि अस्मान् सवेशो अनमीयो भवानः। वास्तुपुरुषमावाहयामि स्थापयामि पूजयामि। वास्तुपुरुष स्तुतिदा विश्वतस्परि हवामहे विश्वतस्पर्युत्रः मृदोऽसि वृषेन्द्रः पुनः स्वस्तिदा भयङ्करः अभयङ्करमावाहयामि स्थापयामि पूजयामि। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्पभद्रं उर्वारुकमेव बन्धनान् मुच्चोर्मुक्षीयमामृतात्। सर्वग्रह सर्व ग्रहमण्डलसहित सर्वम् आवाहयामि, स्थापयामि, पूजयामि। ॐ कलशे प्रधानदेवता आवाहयित्वा प्रधानदेवता आवाहयित्वा ॐ ॐ अस्नैते महनोदे भोगं जग्पश्चिमसूर्यमुच्चरन्त मनपते प्रणयान स्वस्ते मृतमे प्राणाः मृतमाप प्राणायत सर्वपते ओम श्रीते पुनस्मासु चक्षुप्राण महनोदे भोगं जग्पश्चिमसूर्यमुच्चरन्त मनपते प्रणयान स्वस्ते मृतमे प्राणाः मृतमाप प्राणायत सर्वपते ओम श्रीते पुनस्मासु चक्षुप्राण महनोदे भोगं जग्पश्चिमसूर्यमुच्चरन्त मनपते प्रणयान स्वस्ते मृतमे प्राणाः मृतमाप प्राणायत सर्वपते ऐं ग्लं ऐं मनमोवते वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि आन्ध्यान्दिनी नमः आन्ध्यान्दिनी नमो रुद्ररुद्री नमो जिम्मे जिम्नी नमो मोहि मोहिनी नमो स्तंभे स्तंभिनी नमः सर्वदुष्ट प्रदुषाणं सर्ववाक्चित्तचक्षुर्मुखगति जपस्तम्भनं कुरु कुरु ऐं ग्लं नट ओम श्रायपट ऐं ग्लं नमो वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि आन्ध्यान्दिनी नमो रुद्ररुद्री नमो जिम्मे जिम्नी नमो मोहि मोहिनी नमो स्तंभे स्तंभिनी नमः सर्वदुष्ट प्रदुषाणं सर्ववाक्चित्तचक्षुर्मुखगति जपस्तम्भनं कुरु कुरु ऐं ग्लं नट ओम श्रायपट ऐं ग्लं नमो वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि आन्ध्यान्दिनी नमो रुद्ररुद्री नमो जम्बे जम्बिनी नमो मोहि मोहिनी नमो स्तंभे स्तंभिनी नमः सर्वदुष्ट प्रदुषाणं सर्ववाक्चित्त चक्षुर्मुखगति जपस्तम्भनं कुरु कुरु ऐं ग्लं नट ओम श्रायपट ओम धुम धुम मुच्च धुमे धुम धुम काल धुमे धुम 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 वराहि ओम मुट स्वाहा धुम धुम मुच्च धुमे धुम धुम काल धुमे धुम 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 वराहि ओम मुट स्वाहा धुम धुम मुच्च धुमे धुम धुम काल धुमे धुम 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 वराहि ओम मुट स्वाहा केम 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 ग्रासे मघर मुच्च स्वरूपे केम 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 रसम काल मुच्च स्वरूपे केम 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 ग्रास रम रम किरात वराहि ओम स्वाहा केम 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 ग्रासे मघर मुच्च स्वरूपे केम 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 रसम काल मुच्च स्वरूपे केम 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 ग्रास रम रम किरात वराहि ओम मुट स्वाहा ओम केम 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 ग्रासे अघोर मुच्च स्वरूपे केम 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 ग्रसम काल मुच्च स्वरूपे केम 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 ग्रसम काल मुच्च स्वरूपे केम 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 ग्रास रम रम किरात वराहि ओम स्वाहा ओम ह्रीं नमो वराहि गोरे सप्तम डढ ओम ह्रीं नमो वराहि गोरे सप्तम डढ ओम ह्रीं नमो वाराहि गोरे सप्तम डढ कलशस्वरूपेण वाराहि देवी नमः आवाहयामि, स्थापयामि, पूजयामि। वाराहि देवी नमः आवाहयामि, स्थापयामि, पूजयामि। ओम हिरण्यं नामणिं नरदसं चन्द्रामृण्मयीं लक्ष्मीं जातवेद मम कलशस्वरूपेण उन्मत्तवाराहि देवी नमः नवरत्नखचित स्वर्ण सिंहासनसमर्पय श्रीचक्रस्वरूपेण उन्मत्तवाराहि देवी नमः नवरत्नखचित स्वर्ण सिंहासनं तामावह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देङ्गां सुपुरुषाणं श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराहि देवी नमः स्वागतं समर्पयामि। अश्वपुराणमध्यम् आश्रितप्रबोधिनीं श्रीं देवीमुपये श्रीन्मादेवीं श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराहि देवी नमः अर्घ्यं समर्पयामि। कांसोस्मितां हिरण्यप्रकारां मात्रां जलन्तीं दत्तान्तपयन्तीं पद्भ्यस्थितां पद्मोन्नान्तां उपये श्रियं श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराहि देवी नमः पादयो पाद्यं समर्पयामि। चन्द्रां प्रभासां सज्ज्वलन्तीं त्रिलोके अदृष्टमतरां पद्मिनीं शरणमां प्रपद्य लक्ष्मीर्मेण सदां श्रीचक्रस्वरूपेण कलशस्वरूपेण श्री वाराहि देव्यै नमः। श्रीचक्रस्वरूपेण श्रीकलशस्वरूपेण वाराहि देव्यै नमः आचमनीयं समर्पयामि। आचमनीय आदित्यवर्णे तपतो वनस्पतिरुक्षोत्फलवः तस्य फलान् तपतो मायान्तराय सभाय लक्ष्मीः श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराहि देव्यै नमः मधुपर्कं समर्पयामि। मधुपर्कं समर्पयामि। उपैतमां देवता कीर्तसमन्वसः प्रातर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् गन्तुं ददातु मे। श्रीचक्रस्वरूपेण कलशस्वरूपेण श्री उन्मत्तवाराहि देव्यै नमः आचमनीयं समर्पयामि। आचमनीयं समर्पयामि। ॐ कृत्वसामलां ज्येष्ठां लक्ष्मीनाशयाम्यम् अभूतिमसुर्वन्मे गृहात् सानन्दमुपयमे जातवेदसे यतो नितः दिवेदः धनं परिषदुर्गा निविस्वानावे वसन्तं दत्ताद्यग्निः तामग्निवर्णां दत्तज्वलन्तीं रजनीं नमोलयसृष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतदसे नमः। ज्ञेत्वं पारयानभ्यस्मनसुप्रदुर्गा विश्व पूर्त्यबुद्धिफलानुप्रविभवतोकायतनया संयोः विश्वानिनो दुर्गः जातवेदसे दुर्गादिपर्षे त्रिवन्मसाग्नो नानोऽस्माकं बोध्यवतु मनां प्रध्नाच्युतकं समानमग्रमग्निं हुवेम परमासस्तातोजनं परिषदो दुर्गा विश्वाक्षामदेवोति दुर्गा दिग्निः पृथ्मशिकमीड्यो अध्वरेश्वराण चहोतारम्प्य ससि स्वचाग्नि तर्मविप्रस्वस्वव्यञ्जसोपगमाय सस्वको जनिषतन्दवेन्द्र विष्णुरणसञ्जयमानाकस्य पृष्ठमं संवसानो वैष्णवीं लोक इहमादयन्तां गौरीमिमाय सलनां दक्षत् एकपदी द्विपदे सहस्रपदे अष्टापदे नवपदे बुभूषितस्राक्षर परमे व्योमन् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्। महादेव्य च विद्महे ब्रह्मपत्नी धीमहि तन्नो वाणी प्रचोदयात्। गन्धद्वारान्तरदर्शनचपुष्टां करेष्णीं श्रीं कलश श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराही देव्यै नमः। वस्त्रयुग्मं समर्पयामि। उन्मत्तवाराही देव्यै नमः। वस्त्रयुग्मं समर्पयामि। वस्त्रयुग्मं समर्पयामि। ॐ मनसकाममगतिमत्य सचनधीमहि वसनोगनोपमनस्यमयि श्रीश्रीचमेशः श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवाराही देव्यै नमः। कण्ठसूत्रं समर्पयामि। कण्ठसूत्रं समर्पयामि। कर्तमेन प्रजापतमय संभवर्तम श्रीमासे कुले मातृमालिं श्रीचक्रस्वरूपेण कलशस्वरूपेण श्री कलशस्वरूपेण उन्मत्तवराही देव्यै नमः। दिव्यश्री चन्दनं समर्पयामि। आपसृतधान्यचक्लेत वसमे गृहे नित्यदेवीं मातरं श्रीमासे मे कुले पुष्पे पूजयामि। ॐ अहं ह्रीं श्रीं ऐं क्लीं सौः ॐ नमः सुन्दरी उदये देवी श्रीदेवी देवी देवी श्रीदेवी कामेश्वरी भगवान् चिक्लिने बेरण्य मोहनवासिनी महावज्र शिवदूते त्वरिते कुलसुन्दरी नित्यनेन पदकै सर्वमङ्गले चोळमले चित्तमज्य परमेश्वर परमेश्वर मित्रसमयी शिष्टासमयी उड्डसमयी त्रिनाथमयी लोपमुतमयी अगस्तदेवमयी कालसर्पमयी धर्मजन्ममुत्तमयी विष्णुमयी प्रभाकरदेवमयी देवमयी मनोजदेवमयी कल्याणदेवमयी वासुदेवमयी रत्नमयी श्रीरामानन्दमयी हनुమ सिद्धे लक्ष्म सिद्धे कर्म सिद्धे महिमा सिद्धे ई सिद्ध सिद्धे वा सिद्ध सिद्धे पराक्रम सिद्धे भुक्त्वा सिद्धे चे सिद्धे प्रत्व सिद्धे सर्वकाम सिद्धे ब्राह्मी महेश्वरी गौमारी वैष्णवी वाराही इंद्राणी चामुंडे महालक्ष्मी सर्वणे सर्वद्रोणे सर्वाकर्षणे सर्वशंकरे सर्वानुमंत्रि सर्वार्थ साधके सर्वमंत्रमय सौभाग्यचक्रसौम्य संप्रदायोगिनी सर्वसिद्धि प्रद सर्ववेंकट सर्वमंगलकारिणी सर्वकाम प्रद सर्वप्रस्मरण सर्वज्ञमान्य सर्वांग सुंदरे सर्वभाग्यदायिनी सर्वार्थ साधक चक्रस्वामिनी कुलोत्तने योगिनी सर्वज्ञ सर्वसत्य सर्वेश्वर प्रदायिनी सर्वज्ञानमयी सर्वयादिविनाशने सर्वाधार सर्वभय सर्वपापरे सर्वानंदमयी सर्वशकसुमनि वासनी कामेश्वरी मधुरिमलय अरण्य जननी सर्वमुनि बानी जामिनी वासनी अंकुश्री महाकामेश्वरी महावज्र श्री महाभगवान सर्वदत्त प्रदा चक्रस्वामिनी अधरहास्य योगिनी श्री श्री महाभटारके सर्वानंदमयी चक्रस्वामिनी परापरारहस्य योगिनी त्रिपुरे त्रिपुरे त्रिपुर सुंदरी त्रिपुरवासिनी त्रिपुरश्रीः त्रिपुरांब महात्रिपुरसुंदरी महामहा महामानोज्य महामहासत्य महामानंदे महामहास्कंदे महामहा श्रीचक्र साम्राज्ञे नमस्ते नमस्ते नमः। खड्गमालास्तोत्रं समाप्तः। ॐ आर्द्रां पुष्करिणीं सुवर्णामेह महालिनीं सूर्यान्द्रमयीं लक्ष्मीं जातवेद ममावह श्रीचक्रस्वरूपेण कलशस्वरूपेण उन्मत्तवराही देवी नमः। धूपमाग्रापयामि। आर्द्राम्यकर्णीं यस्तिं पिङ्गलां चन्द्रामरणमयीं लक्ष्मीं जातवेद ममावह सूर्यामरणमयीं लक्ष्मीं जातवेद ममावह श्रीचक्रस्वरूपेण कलशस्वरूपेण हनुमन्तवराही देवी नमः। दीपं दर्शयामि। धूपदीपानन्दुद्धाचमनीयं समर्पयामि। नैवेद्यं दामावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं देगां सुपुरुषाणं श्रीचक्रस्वरूपेण कलशस्वरूपेण हनुमन्तवराही देव्यै नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सत्यमत्यान्मशामन्तमसि अङ्गदेवचक्रस्वरूपेण श्री महादेवचन्द्रेण मातलं भद्रकाली समेत वीरभद्रस्वामिने नमः। महाकाली समेत महाकालपुरुषाय तारा समेत अक्षोभ्यवामने नमः। षोडशी समेत पञ्चभक्तशिवाय नमः। भुवनेश्वरी समेत त्र्यम्बके शिवाय नमः। निर्मथ समेत फलान् निवेदयामि। ओम प्राणाय स्वाहा, ओम ज्ञानाय स्वाहा, ओम दानाय स्वाहा, ओम समानाय स्वाहा। ओम मध्ये मध्ये उदकपानीयं समर्पयामि। हस्तो प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्धाचमनीयं समर्पयामि। भोगे फलस्य कर्पूरै नागवलयधरे रक्तमुक्ताचूर्णेन समृद्धं ताम्बूलं मृगवेदं ताम्बूलचर्वणार्थं कुङ्कुमां समर्पयामि। ॐ आनन्दः ॐ यस्य चिः प्रीतो भूत्वा द्विहराज्यमनमोन्द्रि पञ्चदश श्रीकामसन्दीपेत् आनन्दकर्पूर नीराजनं दर्शयामि। नीराजनानन्ददाजं समर्पयामि। आनन्दघृतमचैव चिक्लेत इति श्रुताः ऋषिस्ते पुत्रसुन्दरीदेवता पद्मानने पद्मगुरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षेण सौख्यं नमाम्यहम्। अस्वदाय च गोधाय धनदाय महाधने धनं मे जुषां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्य स्वज विगरदं प्रजानां वासमदायुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रीयमेश्वरीं चन्द्रसूर्याग्निसर्वहभां श्रीमहालक्ष्मीं मुपास्महे। धनमग्निधनं वायुर्धनं सूर्योधनं वसु धनमिन्द्र बृहस्पतिवर्णं सुदेवेन समं सुदामिनो मह्यं ददातु सोमरेण क्रोधः तमाश्रीं लोभो नाशभामतिः। भवन्तगुरुज्ञानमुक्तानां श्रीसूक्तं जपे सदा वर्षन्तु देव भरदेव प्रसिद्धधारोहं ब्रह्मदिशोधिः। पद्मप्रिये पद्मिनि पद्मास्ते पद्मालये पद्मदलाय दर्शि विश्वप्रिये विष्णुमनोनुकूले तत्त्वात् पद्मं महेशनमस्वाय पद्मं संस्थ विपुलघटतटे पद्मपुत्राय दाक्षी गम्भीरावतनाभि स्थानाभरणमतो बृहस्तोत्रिया लक्ष्मीर्दिव्यै गजेन्द्रैः मणिगणगजैः शान्तां मयि नित्यं सा पद्मस्था मम वसतु गृहे सर्वमङ्गलयुक्ते लक्ष्मीं क्षीरमन्त्रराजनीयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवं धनं लौकिकदीपां पुरां श्रीमन्मन्द कटाक्षलब्धब्रह्मदां त्वां त्रैलोक्यवृन्दें दरदां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीं विजयलक्ष्मी सरस्वती श्रीलक्ष्मीं प्रसन्नं मम सर्वदानङ्गसवदुद्राङ्गरैर्वन्तीं कमलासनतां बालकोटिप्रतिमां त्रिनेत्रां भजे मां जगदीश्वरीं तां सर्वमङ्गल माङ्गल्ये शिवे सर्वार्थसाधकशरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते। राजाधिराजाय प्रसेसायने नमो मुम्बै श्रवणाय कुर्महे निसमे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि। यानि गञ्ज पापानि जन्मान्तरभूतानि प्रसन्ति प्रदर्श पदे पदे पापोऽहं पाप हनुमानं पापात्मा पापसम्भवत्राणं कृपया देवी शरणागतवत्सल अन्यदा शरणं नास्ति सोमे शरणं मम तस्मै। देवारं।